ओम श्री गणेशाय नमः। श्रीमत्स्यस्तोत्र। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्ष्यपदोपसर्पणं
मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो आत्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं
यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते
भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां
मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थितियुत्पत्त्यपययेश्वर भक्तानां नः प्रपन्नानां मुख्यो हात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्ष्यपदोपसर्पणं मृषा भवेत् सर्वसृहेत् प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः।